श्रीविष्णवे नमः। अथ श्रीनृसिंहकवचम्। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयास्तूयमानान् मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः। सर्वगोपिस्तम्भवासः भालं मे रक्षतु ध्वनिं। नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः। स्मृतिं मे पातु नृहरिर्मुनिर्वर्यस्तुतिप्रियः। नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः। सर्वविद्याधिपः पातु नृसिंहो रसनां मम। वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः। नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरान्तकृत्। दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ। करौ मे देववरदो नृसिंहः पातु सर्वदा। हृदयं योगिसाध्यश्च निवासः पातु मे हरिः। मध्यं पातु हिरण्याक्षवक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोटयः कट्यां यस्यास्यौ पातु मे कटिं। गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक्। ऊरो मनोभवः पातु जानुनी नररूपधृक्। जङ्घे पातु धराभार हर्ता योऽसौ नृकेसरी। सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षा पुरुषः पातु मे सर्वशस्त्वनुं। महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतो। पश्चिमे पातु सर्वेशो दिशि मे सर्वतो मुखः। नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः। संसारभयतः पातु मृत्योर्मृत्युर्नृकेशरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितं। भक्तिमान् यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घयारुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्यसंशयं। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं। वृक्षिकोरगसम्भूतं विशापहरणं परं। ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणं। भूर्जेत्वा तालपत्रे वा कवचं लिखितं शुभं। करमूले धृतं येन सिद्ध्येयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्यतो नरः। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। 32 सहस्राणि पठेत् शुद्धात्मनां नृणां। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं। तिलकं विनयेद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च। प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरे। तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत्। मनसा चिन्तितं यत्तु सतच्चाप्नोत्यसंशयं। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रोप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं शरनिकरशतैर्दिव्यसिंहं नमामि, दिव्यसिंहं नमामि। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनया स्तूयमानान् मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः। सर्वगोपीस्तम्भवासः भालं मे रक्षतु ध्वनिं। नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः। स्मृतिं मे पातु नृहरिर्मुनिर्वर्यस्तुतिप्रियः। नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः। सर्वविद्याधिपः पातु नृसिंहो रसनां मम। वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः। नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरान्तकृत्। दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ। करौ मे देववरदो नृसिंहः पातु सर्वदा। हृदयं योगिसाध्यश्च निवासः पातु मे हरिः। मध्यं पातु हिरण्याक्षवक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोटयः कट्यां यस्यास्यौ पातु मे कटिं। गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक्। ऊरू मनोभवः पातु जानुनी नररूपधृक्। जङ्घे पातु धराभार हर्ता योऽसौ नृकेसरी। सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षा पुरुषः पातु मे सर्वशस्त्वनुं। महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतो। पश्चिमे पातु सर्वेशो दिशि मे सर्वतो मुखः। नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः। संसारभयतः पातु मृत्योर्मृत्युर्नृकेशरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितं। भक्तिमान् यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घयारुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्यसंशयं। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं। वृक्षिकोरगसम्भूतं विशापहरणं परं। ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणं। भूर्जेत्वा तालपत्रे वा कवचं लिखितं शुभं। करमूले धृतं येन सिद्ध्येयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्यतो नरः। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। 32 सहस्राणि पठेत् शुद्धात्मनां नृणां। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विनयेद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरे। तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत्। मनसा चिन्तितं यत्तु सतच्चाप्नोत्यसंशयं। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं शरनिकरशतैर्दिव्यसिंहं नमामि, दिव्यसिंहं नमामि। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनया स्तूयमानान् मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः। सर्वगोपीस्तम्भवासः भालं मे रक्षतु ध्वनिं। नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः। स्मृतिं मे पातु नृहरिर्मुनिर्वर्यस्तुतिप्रियः। नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः। सर्वविद्याधिपः पातु नृसिंहो रसनां मम। वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः। नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरान्तकृत्। दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ। करौ मे देववरदो नृसिंहः पातु सर्वदा। हृदयं योगिसाध्यश्च निवासः पातु मे हरिः। मध्यं पातु हिरण्याक्षवक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोटयः कट्यां यस्यास्यौ पातु मे कटिं। गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक्। ऊरू मनोभवः पातु जानुनी नररूपधृक्। जङ्घे पातु धराभार हर्ता योऽसौ नृकेसरी। सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षा पुरुषः पातु मे सर्वशस्त्वनुं। महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतो। पश्चिमे पातु सर्वेशो दिशि मे सर्वतो मुखः। नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः। संसारभयतः पातु मृत्योर्मृत्युर्नृकेशरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितं। भक्तिमान् यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घयारुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्यसंशयं। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं। वृक्षिकोरगसम्भूतं विशापहरणं परं। ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणं। भूर्जेत्वा तालपत्रे वा कवचं लिखितं शुभं। करमूले धृतं येन सिद्ध्येयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्यतो नरः। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। 32 सहस्राणि पठेत् शुद्धात्मनां नृणां। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं। तिलकं विनयेद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च। प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरे। तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत्। मनसा चिन्तितं यत्तु सतच्चाप्नोत्यसंशयम्। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं शरनिकरशतैर्दिव्यसिंहं नमामि। दिव्यसिंहं नमामि। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयास्तूयमानान् मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः। सर्वगोपीस्तम्भवासः भालं मे रक्षतु ध्वनिं। नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः। स्मृतिं मे पातु नृहरिर्मुनिर्वर्यस्तुतिप्रियः। नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः। सर्वविद्याधिपः पातु नृसिंहो रसनां मम। वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः। नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरान्तकृत्। दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ। करौ मे देववरदो नृसिंहः पातु सर्वदा। हृदयं योगिसाध्यश्च निवासः पातु मे हरिः। मध्यं पातु हिरण्याक्षवक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोटयः कट्यां यस्यास्यौ पातु मे कटिं। गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक्। ऊरो मनोभवः पातु जानुनी नररूपधृक्। जङ्घे पातु धराभार हर्ता योऽसौ नृकेसरी। सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षा पुरुषः पातु मे सर्वशस्त्वनुं। महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतो। पश्चिमे पातु सर्वेशो दिशि मे सर्वतो मुखः। नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः। ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः। संसारभयतः पातु मृत्योर्मृत्युर्नृकेशरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितं। भक्तिमान् यः पठेन्नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घयारुपजायते। यं यं कामयते कामं तं तं प्राप्नोत्य संशयं। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृक्षिकोरगसम्भूतं विषापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणं भूर्जेत्वा तालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्ध्येयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। 32 सहस्राणि पठेत् शुद्धात्मनां नृणां। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणं तिलकं विनयेद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत्। तस्य रोगाः प्रणश्यन्ति ये च स्युः कुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत्। मनसा चिन्तितं यत्तु सतच्चाप्नोत्यसंशयं। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं शरनिकरशतैर्दिव्यसिंहं नमामि। दिव्यसिंहं नमामि।